ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामावित्र्यावतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीसाद्यास्सु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। ओष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। अमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं इस्सोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। जन्मव्याधिजरा विपत्तिमरणैः अत्यन्त सोपद्रवं संसारस्य विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओं श्रीरामाय नमः। ओं श्री सीतारामाभ्यां नमः। ओं ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्पतिद्वन्द्वं चिकीर्षन् कर्म वानरः। समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैडूर्यवर्णेषु साद्वलेषु महाबलः। धीरः सलिलकल्पेषु विचचार यथा सुखं द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रबुद्ध इव केसरी नीललोहितमाञ्जिष्टः पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम् कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः न सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तस्त्र हृदे नाग इवा बभौ। ससूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अञ्जलिं प्राङ्मुखः कृत्वा पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणां दिशं
प्लवङ्गपवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृत्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः सन् लिलङ्घ इषुवर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमसातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सप्नसुस्राव मदं मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिः निर्वर्तयामास काञ्चनां जनराजतीः मुमोच च शैलो विशालाः समनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिना पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समहासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिपृथिभिः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावनं घोरं ददंसुर्दशनैः शिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावको दीप्ता बिभिदुश्च सहस्रदा यानि चौषधला दजालानि तस्मिन् जातानि पर्वते विषघ्न्यान्यपि नागानां न सेकुः समितुं विषं भिद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैः सह पानभूमिगतं हित्वा हैम मासवद्भाजनं पात्राणि च महार्हाणि कनकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च अर्षभानि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरा पारिहार्यधरा स्त्रियः विस्मितास्तस्मितास्तस्तुः आकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तस्थुराकाशे वीक्षाञ्चक्रुश्च पर्वतं शत्रुवुश्च तथा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेऽम्बरे एष पर्वतसङ्कासो हनूमान् मारुतात्मजः तितीर्षति महावेगः समुद्रं मकरालयं रामार्धं वानरार्धं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं भारं दुष्प्रापं प्राप्तुमिच्छति तिविद्याधरा श्रुत्वा वचस्तेषां महात्मनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुधुवे स च रोमानि चकम्पे चाचलोपमः ननाद सुमहानादं सुमहानिवतोदयतो यदः अनुपूर्व्येन वृत्तं च लाङ्गूलं लोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धम् आप्तवेगस्य पृष्ठतः ददृशे गरुडेनैव ह्रियमानो महोरगः बाहू संस्तम्भयामास महापरिघ सन्निभौ ससाद च कपिः कट्यां चरणौ सञ्चुको च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरान् तेजः सत्त्वं तथा वीर्यम् आविवेश च वीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् आकाशमवलोकयन्
भ्यां दृढमवस्थानं कृता स कपिकुञ्जरः निकुञ्च कर्णो हनुमान् उत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः सरस्वसनविक्रमः गच्छेत् तद्वद्गमिष्यामि लङ्कां रावणपालितां स हि द्रक्ष्यामि इति तां लङ्कायां जानकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्याम्य कृतश्रमः बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणं सर्वथा कृतकार्योऽहम् एष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगात्ते नगरोहितः संहृत्य विटपान् सर्वान् समुत्पेतुः समं ततः समत्तको यष्टिबकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोधये वृक्ष्या न्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः सुशुभे मेघसङ्कासः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवसीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तत् विचित्रं सागरे पततु द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ स महार्णवः पुष्पौघेनानुबद्धेन नानावर्णेन वानरः बभौ मेघ इवाकाशे विद्युद्गणविभूषितः तस्य वेगसमूधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरं तस्याम्बरगतौ बाहु ददृशा ते प्रसारितौ पर्वताग्रान् विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ चापि सोर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशेते पर्वतस्था विवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषि सम्प्रकाशेते चन्द्रसूर्याविवोदितौ मुखं नासिकया तस्य ताम्रया बभौ सन्ध्यया समभिस्पृष्टं यथा तत्सूर्यमण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धेशेनाभिताम्रेण रराज स महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति के यथा निपततुल्काः ह्युत्तरान्ता द्विनिस्मृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो व्यायतः शुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया बध्यमानया
उपरिष्टाच्चरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगामस महाकपिः स तस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानाम् उरसा सैव वर्ष्मणाम् अभिघ्नंस्तु महावेगः पप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निस्मृतः सागरं भीमनिर्घोषं कम्पयाय सतुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पप्लुवे कपिशार्दूलो विकिरन्निवरोदसि मेरुमन्दरसङ्कासान् उद्धतान् स महार्णवे अतिक्रामन्महावेगः तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं सजलं ददा अम्बरस्थं बिबभ्राज शारदाभ्रमिवाततं तिमिरनक्रझषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नि तं कपिशार्दूलं सुपर्ण इति मेनिरे 10 योजन विस्तीर्ण 30 योजन मायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीवा वायुपुत्रानुगामिनी तस्य सा सुशुभे छाया वितता लवणाम्भसि सुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन्मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिना कृष्यमानानि महाभ्राणि चकासिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानन्तु तं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः ततापनहितं सूर्यः प्लवं तं वानरोत्तमं निषेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुभुश्चैनं प्लवमानं विहाय सा यगुश्च देवगन्धर्वाः प्रशंसन्तो महोजसं नागाश्च तुष्टुभुर्यक्षा रक्षांसि विबुधा खगाः प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्धि चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकु सचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखेनातितरिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठा परिघः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिश्चे शैलवर्धितुं तस्मात् संचोदयामि त्वाम् उत्तिष्ठ गिरिसत्तमा स एष कपिशार्दूलः त्वामुपर्येषि वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्मा खमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्या परं पूज्यतमास्तव
కురు సాచివ్యమస్మాకం ననః కార్యమతిక్రమేత్ కర్తవ్యమకృతం కార్యం సతాం మన్యుముదీరయేత్. సలిలాదూర్ధ్వముత్తిష్ఠ తిష్టత్వేష కపిస్త్వయి అస్మాకమతిథిశ్చైవ పూజ్యశ్చ ప్లవతాం వరః చామీకరమహానాభ దేవగంధర్వసేవిత హనుమాంస్త్వయి విశ్రాంతః తతః శేషం గమిష్యతి స ఏష కపిశార్దూలః త్వాముపర్యేతి వీర్యవాన్ కాకుస్థస్యానృశంస్యం చ మైథిల్యాశ్చ వివాసనం శ్రమం చ ప్లవగేంద్రస్య సమీక్ష్యోత్థాతుమర్హసి హిరణ్యనాభో మైనాకో నిశమ్య లవనాంభసః ఉత్పపాత జలాత్తూర్ణం మహాద్రుమ లతాయుతః ససాగర జలం భిత్వా బభూవాభ్యుత్థితస్తదా యథా జలధరం భిత్వా దీప్తరశ్మిర్దివాకరః సమహాత్మా ముహూర్తేన పర్వతః సలిలావృతః దర్శయామాస శృంగాని సాగరేణ నియోజితః శాంతకుంభనిభైః శృంగైః సకిన్నరమహోరగైః ఆదిత్యోదయ సంకాసైః అఖిలగ్భిరివాంబరం తప్తజాంబూనदैः శృంగైః పర్వతస్య సముత్థితైః ఆకాశం శస్త్రసంకాశం అభవత్కాంచనప్రభం జాతరూపమయైః శృంగైః భ్రాజమానైః స్వయం ప్రభైః ఆదిత్య శతసంకాశः శోభవద్గిరిసత్తమः తముత్థితసమసంగేన హనుమానగ్రతస్థితం మధ్యే లవనయతో యస్య విఘ్నోయ మితి నిశ్చితః శతముచ్ఛ్రితమంత్యర్థం మహావేగో మహాకవిః పురసా పాతయామాస జీమూతమివ మారుతః సతథా పాతితస్తేన కపినా పర్వతోత్తమః బుద్ధ్యా తస్య కపేర్వేగం జహర్ష చ ననంద చ తమాకాశగతం వీరం ఆకాశే సముపస్థితః ప్రీతో హృష్టమనా వాక్యం అబ్రవీత్ పర్వతః కపిం మానుషం ధారయన్ రూపమాత్మనః శిఖరే స్థితః దుష్కరం కృతవాన్ కర్మ త్వమిదం వానరోత్తమా నిపత్య మమ శృంగేషు విశ్రమస్య యథా సుఖం రాఘవస్య కులే జాతైః ఉదధిః పరివర్ధితః సత్వాం రామహితే యుక్తం ప్రత్యర్చయతి సాగరః కృతే చ ప్రతికర్తవ్యం ఏష ధర్మ సనాతనః సోయం త్వత్ప్రతికారార్థీ త్వత్తః సమ్మానమర్హతి త్వన్నిమిత్తమనేనాహం బహుమానాత్ ప్రచోదితః తిష్టత్వం కపిశార్దూల మయి విశ్రమగమ్యతాం యోజనానాం శతం చాపి కపిరేష ఖమాప్లుతః తవ సానుషు విశ్రాంతః శేషం ప్రక్రమతామితి తదితం గంధవత్స్వాదు కందమూలఫలం బహు తదాస్వాద్య హరిశ్రేష్ఠ విశ్రాంతోనుగమిష్యసి అస్మాకమపి సంబంధః కపి ముఖ్యత్వయాస్తి వై ప్రఖ్యాతస్త్రిషు లోకేషు మహాగుణ పరిగ్రతః వేగవంత ప్లవంతో ఏ ప్లవంగా మారుతాత్మజ తేషాం ముఖ్యతమం మన్యే త్వామహం కపి కుంజరా అతిథిః కిల పూజార్హః ప్రాకృతోపి విజానత ధర్మం జిజ్ఞాసమానేన కిం పునస్త్వాదృశో మహాన్ త్వం హి దేవవరిష్టస్య మారుతస్య మహాత్మనః పుత్రస్తస్యైవ వేగేన సదృశః కపి కుంజరః పూజితే త్వయి ధర్మజ్ఞ పూజాం ప్రాప్నోతి మారుతః తస్మాత్ త్వం పూజనీయో మే శృణు చాప్యత్యకారణం పూర్వం కృతయుగే తాత పర్వతాః పక్షిణో భవత్ ते हि जग्मुर्दिशः सर्वा गरुडानिल वेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेद वज्रेण तत्र सहस्रशः समामुपागतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्लिप्तः स्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तः प्लवगोत्तमा
गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपिमुख्यमहागुणः तस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहाण कपिसत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठः तं न गो